सीता अनुष्टुप छंदः सीता शक्तिः श्रीमद् हनुमान कीलकम् श्री रामचंद्र प्रीत्यर्थे जपे विनियोगः अथ ध्यानम् ध्यायेदाजानुबाहुं दशरथं बद्धपद्मासनस्थं नीतं वासुवसानं नवकमलतलस्पर्धिनेत्रं प्रसन्नं वामाङ्कारूढसीतामुखकमलविलोचनं नीरदाभं नानालङ्कारदीप्तं दधतमुरुजटां मण्डनं रामचन्द्रम् इति ध्यानम् चरितं रघुनाथस्य शतकोटि प्रविस्तरम् एकैकमक्षरं पूसां महापातकनाशनम् ध्यात्वा नीलोत्पलश्यामौ रामौ राजीवलोचनम् जानकी लक्ष्मणोपेतं जटामुकुटमण्डितम् सासितून धनुर्बाणपाणिन्नक्तञ्चरान्तकम् स्वलीलया जगत्रातुम् आविर्भूतमजं विभुम् राम रक्षां पठे प्राज्ञः पापघ्नीं सर्वकामदां शिरो मे राघवः पातु फालं दशरथात्।